हरिः ओम्। Shri Gurubhyo Namaha. These shlokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaya. Sloka 5. The target, which was just the reflection of a fish in the water, could not be hit even by Arjuna and the others. But you struck it and married Lakshmana, the daughter of the king of Madra. In this manner, you had 8 wives. Then you came to know about the wrongdoings of Bhauma, that is Narakasura, from Indra's words. தசகம் 81 ஸ்லோகம் 5 எளிய அர்த்தம். நீரில் இருந்த மீனின் பிரதிபலிப்பை மட்டுமே இலக்காக கொண்ட அந்த குறி அர்ஜுனன் மற்றும் மற்றவர்களால் கூட அடிக்க முடியவில்லை. ஆனால் நீர் அதை அடித்து மத்ர தேசத்து மன்னனின் மகளான லக்ஷ்மணாவை மணந்தீர். இந்த விதமாக உமக்கு 8 மனைவிகள் இருந்தனர். பின்னர் இந்திரனின் வார்த்தைகளிலிருந்து பௌமனின், அதாவது நரகாசுரன், தவறான செயல்களை பற்றி நீர் அறிந்தீர். വെള്ളത്തിലെ മത്സ്യത്തിന്റെ പ്രതിബിംബം മാത്രമായിരുന്ന ആ ലക്ഷ്യത്തെ അർജുനനും മറ്റുള്ളവർക്ക് പോലും തകർക്കാൻ സാധിച്ചില്ല. പക്ഷേ നീ അതിനെ ആക്രമിച്ച് മാദ്രരാജാവിന്റെ മകളായ ലക്ഷ്മണയെ വിവാഹം കഴിച്ചു. അങ്ങനെ നിനക്ക് 8 ഭാര്യമാരുണ്ടായിരുന്നു. പിന്നെ ഇന്ദ്രന്റെ വാക്കുകളിൽ നിന്നും ഭൗമന്റെ തെറ്റുകളെക്കുറിച്ച് നീ മനസ്സിലാക്കി. ശ്രീമൻ നാരായണീയം ദശകം 81 ശ്ലോക 5. പാർത്ഥ ആദ്യൈഹി അപി അകൃതലവനം പാർത്ഥാദ്യൈരപ്യകൃതലവനം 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 തോയമാത്ര അഭിലക്ഷ്യം തോയമാത്രാഭിലക്ഷ്യം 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 പാർത്ഥാദ്യൈരപ്യകൃതലവനം തോയമാത്രാഭിലക്ഷ്യം പാർത്ഥാദ്യൈരപ്യകൃതലവനം തോയമാത്രാഭിലക്ഷ്യം പാർത്ഥാദ്യൈരപ്യകൃതലവനം തോയമാത്രാഭിലക്ഷ്യം ലക്ഷം ഛിത്വാ ശഫരം അവൃഥാ ലക്ഷം ഛിത്വാ ശഫരമവൃഥാ ലക്ഷം ഛിത്വാ ശഫരമവൃഥാ ലക്ഷം ഛിത്വാ ശഫരമവൃഥാ ലക്ഷ്മണാം മന്ദ്രകന്യാം ലക്ഷ്മണാം മന്ദ്രകന്യാം ലക്ഷ്മണാം മന്ദ്രകന്യാം ലക്ഷം ഛിത്വാ ശഫരമവൃഥാ ലക്ഷ്മണാം മന്ദ്രകന്യാം ലക്ഷം ഛിത്വാ ശഫരമവൃഥാ ലക്ഷ്മണാം മന്ദ്രകന്യാം ലക്ഷം ഛിത്വാ ശഫരമവൃഥാ ലക്ഷ്മണാം മന്ദ്രകന്യാം പാർത്ഥാദ്യൈരപ്യകൃതലവനം തോയമാത്രാഭിലക്ഷ്യം ലക്ഷം ഛിത്വാ ശഫരമവൃഥാ ലക്ഷ്മണാം മന്ദ്രകന്യാം പാർത്ഥാദ്യൈരപ്യകൃതലവനം തോയമാത്രാഭിലക്ഷ്യം ലക്ഷം ഛിത്വാ ശഫരമവൃഥാ ലക്ഷ്മണാം മന്ദ്രകന്യാം പാർത്ഥാദ്യൈരപ്യകൃതലവനം തോയമാത്രാഭിലക്ഷ്യം ലക്ഷം ഛിത്വാ ശഫരമവൃഥാ ലക്ഷ്മണാം മന്ദ്രകന്യാം അഷ്ടൗ ഏവം തവ സമഭവൻ അഷ്ടാവേവം തവ സമഭവൻ അഷ്ടാവേവം തവ സമഭവൻ അഷ്ടാവേവം തവ സമഭവൻ വല്ലഭാഃ തത്ര മധ്യേ വല്ലഭാസ്തത്ര മധ്യേ വല്ലഭാസ്തത്ര മധ്യേ വല്ലഭാസ്തത്ര മധ്യേ അഷ്ടാവേവം തവ സമഭവൻ വല്ലഭാസ്തത്ര മധ്യേ അഷ്ടാവേവം തവ സമഭവൻ വല്ലഭാസ്തത്ര മധ്യേ അഷ്ടാവേവം തമ സമഭവൻ വല്ലഭാസ്തത്ര മധ്യേ. शुश्रुथ त्वं सुरपतिगिरा शुश्रोथ त्वं सुरपतिगिरा शुश्रोथत्वं सुरपतिगिरा शुश्रोथत्वं सुरपतिगिरा। भौम दुश्चेष्टितानि भौम दुश्चेष्टितानि भौम दुश्चेष्टितानि। शुश्रोथत्वं सुरपतिगिरा भौम दुश्चेष्टितानि शुश्रोथत्वं सुरपतिगिरा भौम दुश्चेष्टितानि शुश्रोथत्वं सुरपतिगिरा भौम दुश्चेष्टितानि। अष्टावेवं तव समभवन् वल्लभास्तत्र मध्ये शुश्रोथत्वं सुरपतिगिरा भौम दुश्चेष्टितानि। अष्टावेवं तव समभवन् वल्लभास्तत्र मध्ये शुश्रोथत्वं सुरपतिगिरा भौम दुश्चेष्टितानि। अष्टावेवं तव समभवन् वल्लभास्तत्र मध्ये शुश्रोथत्वं सुरपतिगिरा भौम दुश्चेष्टितानि। अष्टावेवं तव समभवन् वल्लभास्तत्र मध्ये शुश्रोथत्वं सुरपतिगिरा भौम दुश्चेष्टितानि। पार्थाद्यैरप्यकृतलवनं तोयमात्राभिलक्ष्यं लक्ष्यं छित्त्वा शफरमवृथा लक्ष्मणां मन्द्रकन्याम्। अष्टावेवं तव समभवन् वल्लभास्तत्र मध्ये शुश्रोथत्वं सुरपतिगिरा भौम दुश्चेष्टितानि। पार्थाध्यैरप्यकृतलवनं तोयमात्राभिलक्ष्यं लक्ष्यं छित्त्वा शफरमवृथा लक्ष्मणां मन्द्रकन्याम्। अष्टावेवं तव समभवन् वल्लभास्तत्र मध्ये शुश्रोथत्वं सुरपतिगिरा भौम दुश्चेष्टितानि। पार्थाध्यैरप्यकृतलवनं तोयमात्राभिलक्ष्यं लक्ष्यं छित्त्वा शफरमवृथा लक्ष्मणां मन्द्रकन्याम्। अष्टावेवं तव समभवन् वल्लभास्तत्र मध्ये शुश्रोथत्वं सुरपतिगिरा भौम दुश्चेष्टितानि। पार्थाध्यैरप्यकृतलवनं तोयमात्राभिलक्ष्यं लक्ष्यं छित्त्वा शफरमवृथा लक्ष्मणां मन्द्रकन्याम्। अष्टावेवं तव समभवन् वल्लभास्तत्र मध्ये शुश्रोथत्वं सुरपतिगिरा भौम दुश्चेष्टितानि। पार्थाध्यैरप्यकृतलवनं तोयमात्राभिलक्ष्यं लक्ष्यं छित्त्वा शफरमवृथा लक्ष्मणां मन्द्रकन्याम्। अष्टावेवं तव समभवन् वल्लभास्तत्र मध्ये शुश्रोथत्वं सुरपतिगिरा भौम दुश्चेष्टितानि। पार्थाध्यैरप्यकृतलवनं तोयमात्राभिलक्ष्यं लक्ष्यं छित्त्वा शफरमवृथा लक्ष्मणां मन्द्रकन्याम्। अष्टावेवं तव समभवन् वल्लभास्तत्र मध्ये शुश्रोथत्वं सुरपतिगिरा भौम दुश्चेष्टितानि।